श्रीवरमहालक्ष्मी व्रतविधानम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नच्छिदे तस्मै गणाधिपतये नमः। इति गणपतिं सम्प्रार्थ्य दीपं प्रज्वाल्य भोदीपदेवी रूपस्त्वं कर्मसाक्षी ह्यविघ्नकृत् यावत् पूजा समाप्ति स्यात् तावत् त्वं सुस्थिरो भव इति दीपं नमस्कृत्य आगमार्थं तु देवानां गमनार्थं तु रक्षसां कुर्वे घण्टारवं तत्र देवताह्वानलाञ्छनम् इति घण्टानादं कृत्वा अपसर्पन्तु ते भूता ये भूता भूमिसंस्थिताः ये भूता विघ्नकर्तारस्ते नश्यन्तु शिवाज्ञया। पृथ्वी त्वया धृता लोका देवि त्वं विष्णुना धृता त्वं च धारयमान् देवि पवित्रं कुरु चासनम् इति आसने उपविश्य गुरुं सम्प्रार्थयेत्। शङ्कारूपेण मच्चित्तं पङ्खीकृतमभूद्यया किङ्करीयस्य सा माया शङ्कराचार्यमाश्रये। अज्ञानां जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये। विद्याविनयसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विधुशेखरभारतीं सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। अथ संकल्पः। शुभतिथौ शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीये परार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे दण्डकारण्ये गोदावर्याः दक्षिणे तीरे शालिवाहनशके बौद्धावतारे रामक्षेत्रे अस्मिन् वर्तमाने व्यावहारिके चान्द्रमानेन प्रभवादीनां षष्ट्याः संवत्सराणां मध्ये संवत्सरे दक्षिणायने वर्षऋतौ श्रावणमासे शुक्लपक्षे शुभतिथौ भार्गववासरयुक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां शुभतिथौ ममोपात्त समस्त दुरितक्षयद्वारा श्रीपरमेश्वर प्रीत्यर्थम् अस्माकं सहकुटुम्बानां क्षेमस्थैर्य वीर्यविजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं समस्त दुरितोपशान्त्यर्थं समस्त सन्मङ्गलावाप्त्यर्थं समस्त अभ्युदयार्थञ्च धर्मार्थ काममोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थम् इष्टकाम्यार्थसिद्ध्यर्थं मम गृहे धनकनक वस्तुवाहनादि सकलसम्पत्समृद्ध्यर्थं सत्सन्तान सौभाग्यफलावाप्त्यर्थं श्रीवरमहालक्ष्मी प्रीत्यर्थं वर्षे वर्षे कर्तव्यत्वेन विहितां भविष्योत्तरपुराणोक्तप्रकारेण सम्भवद्भिर्नियमैः
सम्भवद्भिरुपचारैश्च यावच्छक्ति ध्यानावाहनादि षोडशोपचार पूजां करिष्ये। तदङ्गत्वेन कलशार्चनं करिष्ये। कलशं गन्धाक्षत पत्रपुष्पैरभ्यर्च्य कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपावसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदो ह्यथर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बुसमाश्रिताः अत्र गायत्री सावित्री शान्तिः पुष्टिकरी तथा आयान्तु देवी पूजार्थं दुरितक्षयकारकाः सर्वे समुद्राः सरितस्तीर्थानि जलदा नदाः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कलशोदकेन पूजाद्रव्याणि पूजोपकरणानि च प्रोक्ष्य देवीं सम्प्रोक्ष्य आत्मानं सम्प्रोक्ष्य अथ निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणपतिपूजां करिष्ये इति महागणपतिपूजां कृत्वा वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सुरासुरशिरोरत्न मरीचिखचिताङ्घ्रये विघ्नान्धकाररवये विघ्नेशाय नमो नमः। महागणपतये नमः। मनोरथान् प्रार्थयामि इति महागणपतिपूजां कृत्वा ततः वरलक्ष्मीपूजार्थं कलशं संस्थाप्य पूजां समारभेत्। पद्मासनां पद्मकरां पद्ममाला विभूषितां क्षीरसागरसम्भूतां हेमवर्णसमप्रभां क्षीरवर्णसमं वस्त्रं दधानां हरिवल्लभां हारकोटीरकेयूरकङ्कणादिविराजितां सुवर्णमुक्ताताटङ्कां पूर्णेन्दुसदृशाननां पितामहादिजननीं लक्ष्मीं रत्नाकरात्मजाम् इन्दिराम् इन्दिरोल्लाससुभगापाङ्गसुन्दरीं भावये भक्तियोगेन कलशेऽस्मिन् मनोहरे। वरलक्ष्मीर्महादेवी सर्वाभरणभूषिता कलशेऽस्मिन् वसेदस्मद्गेहे सौभाग्यकारिणी। अस्मिन् कलशे श्रीवरमहालक्ष्मीम् आवाहयामि स्थापयामि पूजयामि। स्वामिन्यखिललोकेशि यावत् पूजावसानकं तावत् त्वं प्रीतिभावेन कुम्भेऽस्मिन् सन्निधिं कुरु। इति कलशे श्रीवरमहालक्ष्मीम् आवाहयेत्। ततः मण्टपध्यानम्। उत्तप्तोज्ज्वलकाञ्चनेन रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकभित्तिका विरचितैः स्तम्भैश्च हैमैः शुभैः द्वारैश्चामरराजरत्नखचितैः शोभावहैर्मण्टपैः तत्रान्यैरपि चित्रशङ्खधवलैः प्रभ्राजितं स्वस्तिकैः
मुक्ताजालविनम्रमण्टपयुतैर्वज्रैश्च सोपानकैः नानारत्नविनिर्मितैश्च कलशैरत्यन्तशोभावहम् माणिक्योज्ज्वलदीपदीप्तिविलसल्लक्ष्मीविलासास्पदम् ध्यायेन्मण्टपमर्चनेषु सकलेष्वेवं विधं साधकः इति मण्टपं ध्यात्वा अथ द्वारपालपूजां करिष्ये। पूर्वद्वारे द्वारश्रियै नमः, धात्रे नमः, विधात्रे नमः। दक्षिणद्वारे द्वारश्रियै नमः, चण्डाय नमः, प्रचण्डाय नमः। पश्चिमद्वारे द्वारश्रियै नमः, गङ्गायै नमः, यमुनायै नमः। उत्तरद्वारे द्वारश्रियै नमः, शङ्खनिधये नमः, पद्मनिधये नमः। मध्ये श्रीवरमहालक्ष्म्यै नमः इति द्वारपालपूजां समर्पयामि। अथ पीठपूजां करिष्ये। आधारशक्त्यै नमः, मूलप्रकृत्यै नमः, कूर्माय नमः, अनन्ताय नमः, पृथिव्यै नमः, क्षीरसागराय नमः, रत्नद्वीपाय नमः, रत्नमण्टपाय नमः, ऐरावताय नमः, पुण्डरीकाय नमः, वामनाय नमः, कुमुदाय नमः, अञ्जनाय नमः, पुष्पदन्ताय नमः, सार्वभौमाय नमः, सुप्रतीकाय नमः। रत्नमण्टपाय नमः, सिंहासनाय नमः, तन्मध्ये श्रीवरमहालक्ष्म्यै नमः। पीठपूजां समर्पयामि। अथ ध्यानम्। पद्मासने पद्मकरे सर्वलोकैकपूजिते नारायणप्रिये देवी सुप्रीता भव सर्वदा। क्षीरोदार्णवसम्भूते कमले कमलालये सुस्थिरा भव मे गेहे सुरासुरनमस्कृते। श्रीवरमहालक्ष्म्यै नमः ध्यायामि। सर्वमङ्गलमाङ्गल्ये विष्णुवक्षस्थलालये आवाहयामि देवि त्वां सुप्रीता भव सर्वदा। श्रीवरमहालक्ष्म्यै नमः आवाहयामि। ततः दोरस्थापनम्। बालभानुप्रतीकाशे पूर्णचन्द्रनिभानने सूत्रेऽस्मिन् सुस्थिरा भूत्वा प्रयच्छ बहुलान् वरान् इति नवग्रन्थियुक्तदोरस्थापनम्। सूर्यायुतनिभस्फूर्ते स्फुरद्रत्नविभूषितम् सिंहासनमिदं देवि स्थीयतां सुरपूजिते। श्रीवरमहालक्ष्म्यै नमः रत्नसिंहासनं समर्पयामि। सुवासितजलं रम्यं सर्वतीर्थसमुद्भवं पाद्यं गृहाण देवि त्वं सर्वदेव नमस्कृते। श्रीवरमहालक्ष्म्यै नमः। पादारविन्दयोः पाद्यं पाद्यं समर्पयामि। शुद्धोदकञ्च पात्रस्थं गन्धपुष्पादिमिश्रितम् अर्घ्यं दास्यामि ते देवि गृहाण सुरपूजिते। श्रीवरमहालक्ष्म्यै नमः। हस्तेषु अर्घ्यमर्घ्यं समर्पयामि। सुवर्णकलशानीतं चन्दनागरुसंयुतं गृहाणाचमनं देवि मया दत्तं शुभप्रदे। श्रीवरमहालक्ष्म्यै नमः। मुखे आचमनीयमाचमनीयं समर्पयामि। महालक्ष्मी महादेवी मध्वाज्यदधिसंयुतं मधुपर्कं गृहाणेमं मधुसूदनवल्लभे। श्रीवरमहालक्ष्म्यै नमः। मधुपर्कं निवेदयामि। मधुपर्कधारणानन्तरम् आचमनीयमाचमनीयं समर्पयामि।
పంచామృతేన స్నపయిష్యే సురభేస్తు సముద్భూతం దేవానామపి దుర్లభం పయోదదామి దేవేశి స్నానార్థం ప్రతిగృహ్యతాం చంద్రమండల సంకాశం సర్వదేవ ప్రియం హి యత్ దదామి దధి దేవేశి స్నానార్థం ప్రతిగృహ్యతాం ఆజ్యం సురాణామాహారం ఆజ్యం యజ్ఞే ప్రతిష్ఠితం ఆజ్యం పవిత్రం పరమం స్నానార్థం ప్రతిగృహ్యతాం ఇదం మధుమయా దేవి దత్తం తుష్ట్యర్థమేవ చ గృహాణ దేవదేవేశి మమ శాంతిప్రదా భవ ఇక్షుదండ సముద్భూతాం శర్కరాం మధురాం శుభాం స్నానాయతే మయా దత్తాం గృహాణ పరమేశ్వరీ పయోదధిఘృతోపేతం శర్కరా మధు సంయుతం పంచామృతస్నానమిదం గృహాణ కమలాలయే శ్రీవరమహాలక్ష్మ్యై నమః ఫలపంచామృతస్నానం సమర్పయామి శుద్ధోదకేన స్నపయిష్యే దేవి ప్రపన్నార్త్యహరే ప్రసీద ప్రసీద మాతర్జగతోऽఖిలస్య ప్రసీద విశ్వేశ్వరి పాహి విశ్వం త్వమీశ్వరీ దేవి చరాచరస్య ఆధారభూతా జగతస్త్వమేకా మహీస్వరూపేణ యతస్థితాసి అపాం స్వరూపస్థితయా త్వయైతత్ ఆప్యాయతే కృత్స్నమలంఘ్య వీర్యే త్వం వైష్ణవీ శక్తిరనంతవీర్యా విశ్వస్య బీజం పరమాసి మాయా సమ్మోహితం దేవి సమస్తమేతత్ త్వం వై ప్రసన్నా భువి ముక్తిహేతుః విద్యాః సమస్తాస్తవ దేవి భేదాః స్త్రియః సమస్తాః సకలా జగత్సు త్వయైకయా పూరితమంబయైతత్ కాతే స్తుతిస్తవ్య పరాపరోక్తిః సర్వభూతా యదా దేవి భుక్తిముక్తిప్రదాయిని త్వం స్తుతా స్తుతయే కావా భవంతు పరమోక్తయః ఫలతోయైర్గంధతోయైః నారికేలకుశోదకైః స్నానం పుణ్యజలైర్యుక్తం గృహాణ సురనాయకీ గంగాజలం సమానీతం మహాదేవశిరస్థితం శుద్ధోదకస్నానమిదం గృహాణ విధుసోదరీ శ్రీవరమహాలక్ష్మ్యై నమః శుద్ధోదకస్నానం సమర్పయామి స్నానానంతరం ఆచమనీయం సమర్పయామి సురార్చితాంఘ్రియుగలే దుకూలవసనప్రియే వస్త్రయుగ్మం ప్రదాస్యామి గృహాణ హరివల్లభే శ్రీవరమహాలక్ష్మ్యై నమః వస్త్రయుగ్మం సమర్పయామి తప్తహేమకృతం దేవి ముక్తామణివిరాజితం ఉపవీతమిదం దేవి గృహాణత్వం శుభప్రదే శ్రీవరమహాలక్ష్మ్యై నమః ఉపవీతం సమర్పయామి మాంగళ్యమణిసంయుక్తం ముక్తాఫలసమన్వితం దత్తం మంగళసూత్రం తే గృహాణ హరివల్లభే శ్రీవరమహాలక్ష్మ్యై నమః కంఠసూత్రం సమర్పయామి కేయూరకంకణే దివ్యే హారనూపురమేఖలాః విభూషణాన్యమూల్యాని గృహాణ ఋషిపూజితే శ్రీవరమహాలక్ష్మ్యై నమః ఆభరణాని సమర్పయామి సౌభాగ్యసుఖదే దేవి సర్వమంగళదాయికే హరిద్రాం తే ప్రయచ్ఛామి గృహాణ వరదా భవ శ్రీవరమహాలక్ష్మ్యై నమః
हरिद्राचूर्णं समर्पयामि कुङ्कुमं कान्तिदं दिव्यं सर्वकामफलप्रदं सर्वदेवैश्च सम्पूज्ये गृहाण परमेश्वरी श्रीवरमहालक्ष्म्यै नमः। कुङ्कुमचूर्णं समर्पयामि। महादेवि नमस्तुभ्यं सन्ध्यावदरुणप्रभं वीरालङ्करणं दिव्यं सिन्दूरं प्रतिगृह्यतां श्रीवरमहालक्ष्म्यै नमः। सिन्दूरं समर्पयामि। कर्पूरागरुकस्तूरीरोचनादिभिरन्वितं गन्धं दास्याम्यहं देवि प्रीत्यर्थं प्रतिगृह्यतां श्रीवरमहालक्ष्म्यै नमः। दिव्यपरिमलगन्धान् धारयामि। अक्षतान् धवलान् देवि शालेयां स्तण्डुलान् शुभान् हरिद्राकुङ्कुमोपेतान् गृह्यतामब्धिपुत्रिके श्रीवरमहालक्ष्म्यै नमः। अक्षतान् समर्पयामि। मल्लिकाजातिकुसुमैः चम्पकैर्वकुलैरपि शतपत्रैश्च कल्हारैः पूजयामि हरिप्रिये श्रीवरमहालक्ष्म्यै नमः। पुष्पाणि समर्पयामि। श्रीवरमहालक्ष्म्यै नमः। पुष्पमालिकां समर्पयामि। अथ अङ्गपूजां करिष्ये। रमायै नमः। पादौ पूजयामि। क्षीराब्धितनयायै नमः। गुल्फौ पूजयामि। पद्मायै नमः। जानुनी पूजयामि। कमलायै नमः। जङ्घे पूजयामि। सर्वसम्पत्प्रदायिन्यै नमः। ऊरू पूजयामि। इन्दिरायै नमः। कटिं पूजयामि। विष्णुवल्लभायै नमः। नाभिं पूजयामि। कमलवासिन्यै नमः। कुक्षिं पूजयामि। सर्वदायिन्यै नमः। उदरं पूजयामि। हरिप्रियायै नमः। हृदयं पूजयामि। मङ्गलदेवतायै नमः। वक्षस्थलं पूजयामि। श्रियै नमः। स्तनौ पूजयामि। लोकमात्रे नमः। बाहू पूजयामि। कमलहस्तायै नमः। हस्तान् पूजयामि। वरप्रदायै नमः। भुजौ पूजयामि। कम्बुकण्ठ्यै नमः। कण्ठं पूजयामि। श्रुतिस्तुतायै नमः। श्रोत्रे पूजयामि। लोकजनन्यै नमः। नेत्रे पूजयामि। प्रसन्नवदनायै नमः। मुखं पूजयामि। इन्दिरायै नमः। ललाटं पूजयामि। क्षीरसागरकन्यकायै नमः। शिरः पूजयामि। श्रीवरमहालक्ष्म्यै नमः। सर्वाण्यङ्गानि पूजयामि। ततः देव्याः पुरतः नूतनदोरकं संस्थाप्य ग्रन्थिपूजां कुर्यात्। ग्रन्थिपूजां करिष्ये। रमायै नमः। प्रथमग्रन्थिं पूजयामि। सर्वमङ्गलायै नमः। द्वितीयग्रन्थिं पूजयामि। कमलवासिन्यै नमः। तृतीयग्रन्थिं पूजयामि। मन्मथजनन्यै नमः। चतुर्थग्रन्थिं पूजयामि। विष्णुवल्लभायै नमः। पञ्चमग्रन्थिं पूजयामि। क्षीराब्धिकन्यकायै नमः। षष्ठग्रन्थिं पूजयामि। लोकमात्रे नमः। सप्तमग्रन्थिं पूजयामि। जगज्जनन्यै नमः।
अष्टमग्रन्थिं पूजयामि। पद्महस्तायै नमः। नवमग्रन्थिं पूजयामि। श्रीवरमहालक्ष्म्यै नमः। ग्रन्थिपूजां समर्पयामि। अथ पत्रपूजां करिष्ये। महालक्ष्म्यै नमः। मरुवकपत्रं समर्पयामि। क्षेमङ्कर्यै नमः। दमनपत्रं समर्पयामि। त्रिपुरसुन्दर्यै नमः। तुलसीपत्रं समर्पयामि। मायै नमः। सेवन्तिकापत्रं समर्पयामि। विष्णुप्रियायै नमः। विष्णुक्रान्तिपत्रं समर्पयामि। लोकमात्रे नमः। चम्पकपत्रं समर्पयामि। भार्गव्यै नमः। करवीरपत्रं समर्पयामि। रमायै नमः। जातिपत्रं समर्पयामि। श्रीवरमहालक्ष्म्यै नमः। समस्तपत्राणि समर्पयामि। अथ पुष्पपूजां करिष्ये। रमायै नमः। जातिपुष्पं समर्पयामि। इन्दिरायै नमः। केतकीपुष्पं समर्पयामि। पद्मप्रियायै नमः। पुन्नागपुष्पं समर्पयामि। कमलवासिन्यै नमः। कमलपुष्पं समर्पयामि। हरिप्रियायै नमः। मल्लिकापुष्पं समर्पयामि। लोकमात्रे नमः। पारिजातपुष्पं समर्पयामि। विष्णुवल्लभायै नमः। उत्पलपुष्पं समर्पयामि। भार्गव्यै नमः। सेवन्तिकापुष्पं समर्पयामि। लोकेश्वर्यै नमः। सुगन्धराजपुष्पं समर्पयामि। तुष्ट्यै नमः। चम्पकपुष्पं समर्पयामि। श्रीवरमहालक्ष्म्यै नमः। समस्तपुष्पाणि समर्पयामि। अथ अष्टोत्तरशतनामपूजां करिष्ये। प्रकृत्यै नमः। विकृत्यै नमः। विद्यायै नमः। सर्वभूतहितप्रदायै नमः। श्रद्धायै नमः। विभूत्यै नमः। सुरभ्यै नमः। परमात्मिकायै नमः। वाचे नमः। पद्मालयायै नमः। पद्मायै नमः। शुचये नमः। स्वाहायै नमः। स्वधायै नमः। सुधायै नमः। धन्यायै नमः। हिरण्मय्यै नमः। लक्ष्म्यै नमः। नित्यपुष्टायै नमः। विभावर्यै नमः। अदित्यै नमः। दित्यै नमः। दीप्तायै नमः। वसुधायै नमः। वसुधारिण्यै नमः। कमलायै नमः। कान्तायै नमः। कामाक्ष्यै नमः। क्रोधसम्भवायै नमः। अनुग्रहप्रदायै नमः। बुद्ध्यै नमः। अनघायै नमः। हरिवल्लभायै नमः। अशोकायै नमः। अमृतायै नमः। दीप्तायै नमः। लोकशोकविनाशिन्यै नमः। धर्मनिलयायै नमः। करुणायै नमः। लोकमात्रे नमः। पद्मप्रियायै नमः। पद्महस्तायै नमः। पद्माक्ष्यै नमः। पद्मसुन्दर्यै नमः। पद्मोद्भवायै नमः। पद्ममुख्यै नमः। पद्मनाभप्रियायै नमः। रमायै नमः। पद्ममालाधरायै नमः। देव्यै नमः। पद्मिन्यै नमः। पद्मगन्धिन्यै नमः। पुण्यगन्धायै नमः। सुप्रसन्नायै नमः। प्रसादाभिमुख्यै नमः। प्रभायै नमः। चन्द्रवदनायै नमः। चन्द्रायै नमः। चन्द्रसहोदर्यै नमः। चतुर्भुजायै नमः। चन्द्ररूपायै नमः। इन्दिरायै नमः। इन्दुशीतलायै नमः। आह्लादजनन्यै नमः।
पुष्ट्यै नमः शिवायै नमः शिवकर्यै नमः सत्यै नमः विमलायै नमः विश्वजनन्यै नमः तुष्ट्यै नमः दारिद्र्यनाशिन्यै नमः प्रीतिपुष्करिण्यै नमः शान्तायै नमः शुक्लमाल्याम्बरायै नमः श्रियै नमः भास्कर्यै नमः बिल्वनिलयायै नमः वरारोहायै नमः यशस्विन्यै नमः वसुन्धरायै नमः उदाराङ्गायै नमः हरिण्यै नमः हेममालिन्यै नमः धनधान्यकर्यै नमः सिद्ध्यै नमः स्त्रैणसौम्यायै नमः शुभप्रदायै नमः नृपवेश्मगतानन्दायै नमः वरलक्ष्म्यै नमः वसुप्रदायै नमः शुभायै नमः हिरण्यप्राकारायै नमः समुद्रतनयायै नमः जयायै नमः मङ्गलायै देव्यै नमः विष्णुवक्षस्थलस्थितायै नमः विष्णुपत्न्यै नमः प्रसन्नाक्ष्यै नमः नारायणसमाश्रितायै नमः दारिद्र्यध्वंसिन्यै नमः देव्यै नमः सर्वोपद्रववारिण्यै नमः नवदुर्गायै नमः महाकाल्यै नमः ब्रह्मविष्णुशिवात्मिकायै नमः त्रिकालज्ञानसम्पन्नायै नमः भुवनेश्वर्यै नमः श्रीवरमहालक्ष्म्यै नमः नामपूजां समर्पयामि। धूपः दशाङ्गं गुग्गुलोपेतं सुगन्धं च मनोहरं धूपं दास्यामि देवेशि वरलक्ष्मि गृहाणतं श्रीवरमहालक्ष्म्यै नमः धूपमाघ्रापयामि। घृताक्तवर्तिसंयुक्तम् अन्धकारविनाशकं दीपं दास्यामि ते देवी गृहाणमुदिता भव श्रीवरमहालक्ष्म्यै नमः दीपं दर्शयामि। धूपदीपानन्तरम् आचमनीयं समर्पयामि। ततः पायस भक्ष्य भोज्य शाल्यन्न नारिकेलखण्ड फलादिकं देव्याः पुरतः संस्थाप्य नैवेद्यं प्रोक्षयेत्। यो देवः सविता अस्माकं धियो धर्मादिगोचरः प्रेरयेत् तस्य यद्भर्गस्तद्वरेण्यमुपास्महे। गुडमुद्गादिसंयुक्तं पूर्णगर्भं मनोहरं मोदकापूपसंयुक्तं दध्यन्नं मधुपायसं नानापाकसमायुक्तं सूपशाल्यन्नसंयुतं रसायनोपदंशादि नैवेद्यं प्रतिगृह्यताम्। नैवेद्यं षड्रसोपेतं दधिमध्वाज्यसंयुतं नानाभक्ष्यफलोपेतं गृहाण हरिवल्लभे श्रीवरमहालक्ष्म्यै नमः। नानाविधभक्ष्यभोज्यादिकं निवेदयामि। प्राणाय नमः, अपानाय नमः, व्यानाय नमः, उदानाय नमः, समानाय नमः, ब्रह्मणे नमः, श्रीवरमहालक्ष्म्यै नमः। नैवेद्यं निवेदयामि। घनसारसुगन्धेन मिश्रितं पुष्पवासितं पानीयं गृह्यतां देवी शीतलं सुमनोहरं श्रीवरमहालक्ष्म्यै नमः।
अमृतपानीयं समर्पयामि। मध्ये मध्ये स्वादूदकं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। पादप्रक्षालनं समर्पयामि। पुनराचमनीयं समर्पयामि। पूगीफलसमायुक्तं नागवल्लीदलैर्युतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम्। श्रीवरमहालक्ष्म्यै नमः। पूगीफलताम्बूलं निवेदयामि। अथ फलसमर्पणम्। इदं फलं मया देवि स्थापितं पुरतस्तव, तेन मे सुफलावाप्तिः भवेत् जन्मनि जन्मनि। श्रीवरमहालक्ष्म्यै नमः। फलानि समर्पयामि। ततः मङ्गलनीराजनम्। नीराजनं समानीतं कर्पूरेण समन्वितं तुभ्यं दास्याम्यहं देवि गृह्यतां विष्णुवल्लभे। ज्योतिर्मयस्वरूपायै सर्वलोकतमोपहे नीराजनं प्रदास्यामि गृह्यतां भक्तवत्सले। श्रीवरमहालक्ष्म्यै नमः। कर्पूरमङ्गलनीराजनं दर्शयामि। रक्षां धारयामि। ततः पुष्पाणि गृहीत्वा मन्त्रपुष्पम्। पुष्पाञ्जलिं गृहाणेमं पुरुषोत्तमवल्लभे। भक्त्या समर्पितं देवि सुप्रीता भव सर्वदा। ब्रह्माद्यैरर्चितपदे कलदातसमप्रभे। हेमारविन्दमाल्याद्यैः मन्त्रपुष्पं ददाम्यहम्। देवि सर्वजगद्रूपे देवतानामभीष्टदे। पुष्पाञ्जलिं प्रदास्यामि सर्वसिद्धिप्रदायिनी। श्रीवरमहालक्ष्म्यै नमः। मन्त्रपुष्पं समर्पयामि। ततः प्रदक्षिणम्। दामोदरप्रिये देवि नमस्त्रैलोक्यनायकी। हरिकान्ते नमस्तेऽस्तु त्राहि मां दुःखसागरात्। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। श्रीवरमहालक्ष्म्यै नमः। प्रदक्षिणं समर्पयामि। नमस्त्रैलोक्यजननि नमस्ते विष्णुवल्लभे। त्राहि मां भक्तवरदे वरलक्ष्मि नमो नमः। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वरी। श्रीवरमहालक्ष्म्यै नमः। नमस्कारान् समर्पयामि। ततः दोरग्रहणम्। सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशिनी। दोरकं प्रतिगृह्णामि सुप्रीता भव सर्वदा। दारिद्र्यसागरे मग्ना भीताहं भवभीतिभिः। दोरं गृह्णामि कमले ममाभीष्टप्रदा भव। कमले दोररूपेण स्थिते सर्वाघहारिणि। नमस्त्रैलोक्यजननि दारिद्र्यं मे निवारय। अथ दोरबन्धनम्। नवतन्तुसमायुक्तं नवग्रन्थिसमन्वितं बध्नामि दक्षिणे हस्ते दोरकं हरिवल्लभे। करिष्यामि व्रतं देवि त्वद्भक्तस्त्वत्परायणः। श्रियं देहि यशो देहि सौभाग्यं देहि मे शुभे। इति दोरबन्धनम्। श्रीवरमहालक्ष्म्यै नमः।
प्रसन्नार्घ्यं करिष्ये। क्षीरोदार्णवसम्भूते विष्णुपत्नि सुशोभने अर्घ्यं गृहीत्वा त्वं देवी सर्वाभीष्टं च देहि मे। श्रीवरमहालक्ष्म्यै नमः। इदमर्घ्यमिदमर्घ्यं गोक्षीरेण युतं देवी गन्धपुष्पसमन्वितम् अर्घ्यं गृहाण वरदे वरलक्ष्मि नमोऽस्तु ते। श्रीवरमहालक्ष्म्यै नमः। इदमर्घ्यमिदमर्घ्यं प्रसन्नार्घ्यं समर्पयामि। प्रार्थनां करिष्ये। क्षीरार्णवसमुद्भूते कमले कमलालये प्रयच्छ सर्वकामांश्च विष्णुवक्षस्थलालये। दीर्घमायुर्धनं धान्यं सौमङ्गल्यं च पुत्रतां देहि मे देवि सुप्रीते पशुरत्नातिसम्पदः। वरलक्ष्मि महादेवी सर्वकामप्रदायिनी यन्मया च कृतं देवी परिपूर्णं कुरुष्व तत्। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्याम् अभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खमुख्यनिधिभिः युक्तां सदा शक्तिभिः या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरनमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैः मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता वसतु मम गृहे सर्वमाङ्गल्ययुक्ता। सरसिजनिलये सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। आयुरारोग्यमैश्वर्यं पुत्रपौत्रादिकान् वरान् शत्रुक्षयं महालक्ष्मी प्रयच्छ करुणानिधे। पद्मासने पद्मकरे सर्वलोकैकपूजिते नारायणप्रिये देवी सुप्रीता भव सर्वदा। श्रीवरमहालक्ष्म्यै नमः। मनोरथान् प्रार्थयामि। अथ उपायनदानम्। आचरित वरमहालक्ष्मीव्रतसाद्गुण्यार्थम् उपायनदानं करिष्ये। एवं सम्पूज्य कल्याणीं वरलक्ष्मीं स्वशक्तितः दातव्यं द्वादशापूपं वायनं हि द्विजातये। श्रीवरमहालक्ष्मी प्रीत्यर्थम् इदमुपायनं सदक्षिणाकं सफलताम्बूलं तुभ्यमहं सम्प्रददे। इंदिरा प्रतिगृह्णाति इंदिरा वै ददाति च इंदिरा तारकोभाभ्याम् इंदिरायै नमो नमः। हिरण्यगर्भगर्भस्थं हेमबीजं विभावसोः अनन्तपुण्यफलदम् अतः शान्तिं प्रयच्छ मे। अनेन उपायनदानेन श्रीवरमहालक्ष्मीः प्रीयताम्। ततः कथाश्रवणम्।
शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युस्तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। कैलासशिखरे रम्ये नानागणनिषेविते मन्दारविटपिप्रान्ते नानामणिविभूषिते पाटलाशोकपुन्नाग खर्जूरवकुलान्विते कुबेरवरुणेन्द्रादि दिक्पालैश्च समावृते नारदागस्त्य वाल्मीकि पराशरसमावृते रत्नपीठे सुखासीनं शङ्करं लोकशङ्करं पप्रच्छ गौरी सन्तुष्टा लोकानुग्रहकाम्यया। गौर्युवाच भगवन् सर्वलोकेश सर्वभूतहिते रता यद्रहस्यमिदं पुण्यं तदा चक्ष्व ममानघा। ईश्वर उवाच व्रतानामुत्तमं नाम सर्वसौभाग्यकारणं सर्वसम्पत्प्रदं शीघ्रं पुत्रपौत्रप्रवर्धनं। वरलक्ष्मीव्रतं नाम व्रतमस्ति मनोहरं शुक्ले श्रावणिके मासि पूर्णिमोपान्त्यभार्गवे। यदा तु नारी वर्तेत व्रते तस्याः फलं शृणु। गौर्युवाच विधिना केन कर्तव्यं तत्र का नाम देवता कयाचाराधिता पूर्वं सा काभूत् सन्तुष्टमानसा। ईश्वर उवाच वरलक्ष्मीव्रतं पुण्यं वक्ष्यामि शृणु पार्वती। कुण्डिनं नाम नगरं सर्वमण्डनमण्डितं हेमप्राकारसंयुक्तं चामीकरगृहोज्ज्वलं तत्राभूद्ब्राह्मणी काचित् नाम्ना चारुमती श्रुता। पतिभक्तिरता साध्वी श्वश्रूश्वशुरयोर्मता कलावती सा विदुषी सततं मञ्जुभाषिणी। तस्याः प्रसन्नचित्तायाः लक्ष्मी स्वप्नगता तदा। ये हि कल्याणि भद्रं ते वरलक्ष्मीः समागता। नभो मासे पूर्णिमायां नातिक्रान्ते भृगोर्दिने मत्पूजा तत्र कर्तव्या वरं दास्यामि काङ्क्षितम्। इत्युक्तां वरलक्ष्मीं सा तुष्टावपरया मुदा। नमस्ते सर्वलोकानां जनन्यै पुण्यमूर्तये शरण्ये त्रिजगद्वन्द्ये विष्णुवक्षस्थलालये। त्वयावलोकितः सद्यः स धन्यः स गुणान्वितः सश्लाघ्यः स कुटुम्बी च स शूरः स च पण्डितः। जन्मान्तरसहस्रेषु किं मया सुकृतं कृतम् अतस्त्वत्पादयुगलं पश्यामि हरिवल्लभे। एवं स्तुता सा कमला प्रादात् तस्यै बहून् वरान्। ततश्चारुमती साध्वी स्वप्नादुत्थाय सम्भ्रमात् तत्सर्वं कथयामास बन्धूनां पुरतस्तदा। श्रुत्वा तु बान्धवाः सर्वे साधु साध्विति चाब्रुवन्। तथैव करवामेति तदा गमनकाङ्क्षिणः भाग्योदयेन सम्प्राप्ते वरलक्ष्मीदिने तथा। स्त्रियः प्रसन्नहृदयाः निर्मलाश्चित्रवाससः नूतनैस्तण्डुलैः पूर्णे कुम्भे च वटपल्लवैः। सायं चारुमती मुख्याः चक्रुः पूजां प्रयत्नतः पद्मासने पद्मकरे सर्वलोकैकपूजिते। नारायणप्रिये देवी सुप्रीता भव सर्वदा।
इत्यादि मन्त्रैः सकलैः उपचारान् यथाक्रमं कृत्वा तु दक्षिणे हस्ते नवसूत्रं दधुस्त्रियः हविष्यं सघृतं चैव वरलक्ष्म्यै न्यवेदयन् गन्धादिभिरलङ्कृत्य सुशीलं वृद्धभूसुरं तस्मै दत्त्वा वायनं च 12 ततो देवी समीपे तु हविष्यं चक्रुरङ्गनाः अथ लक्ष्मीप्रसादेन मुक्ता माणिक्यभूषिताः नूपुराक्रान्तचरणाः मणिकाञ्चनभूषणाः पुत्रपौत्रैः परिवृताः धनधान्यसमृद्धिभिः अन्नदानरता नित्यं बन्धुपोषणतत्पराः स्वं स्वं सद्मसमाजग्मुः हस्त्यश्वरथसङ्कुलम् अन्योन्यं कथयामासुः श्रुतं चारुमतीमुखात् इदं सत्यं नरो भद्राणि पश्यति वयं चारुमतीमुख्याः उपलब्धमनोरथाः पुण्या चारुमती धन्या भूयो भाग्यवती चिरं स्वयं यस्मान्महालक्ष्म्या बोधितं हि व्रतोत्तमम् इति चारुमतीं साध्वीं तुष्टुवुस्तत्र योषितः वरलक्ष्मीव्रतं नाम तदादिभुवि विश्रुतम् एतत्ते सर्वमाख्यातं व्रतानामुत्तमं व्रतं य इदं शृणुयाद्वापि श्रावयेद्वा समाहितः सिद्ध्यन्ति सर्वकार्याणि वरलक्ष्मीप्रसादतः इति श्रीभविष्योत्तरपुराणे वरमहालक्ष्मीव्रतकथा सम्पूर्णा। स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। श्रीवरमहालक्ष्म्यै नमः। अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वरि ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः भयशोकमनस्तापाः नश्यन्तु मम सर्वदा पद्मासने पद्मकरे सर्वलोकैकपूजिते नारायणप्रिये देवी सुप्रीता भव सर्वदा। श्रीवरमहालक्ष्म्यै नमः। मनोरथान् प्रार्थयामि पुनः पूजां करिष्ये। छत्रं धारयामि चामरेण बीजयामि नृत्यं दर्शयामि गीतं श्रावयामि दर्पणं दर्शयामि अश्वमारोपयामि गजमारोपयामि आन्दोलिकामारोपयामि समस्तराजोपचार देवोपचार पूजां समर्पयामि। पूजा समर्पणम्। यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतम्। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। अनेन मया कृत श्रीवरलक्ष्मीव्रतविधानेन भगवती सर्वात्मिका श्रीवरमहालक्ष्मीः सुप्रीता सुप्रसन्ना वरदा भवतु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।